ओम श्री नमः हरि ओम। प्राक्कक्षायां मण्डनमिश्राणां पार्थसारथिमिश्राणां च प्रवर्तनविषये कः आशयः इति अंशः दृष्टः आसीत्। इदानीं तत्रैव विशेषतः पार्थसारथि विशेषतः पार्थसारथिः इति अस्ति। इति तु पार्थसारथिः वस्तुतस्तु पार्थसारथेरपि अभिधालिङ्गर्थः इति पक्षः न सम्मतः। अभिधा लिङ्गर्थः अभिधा नाम शक्तिरेव लिङ्गर्थः। अर्थभावनाभिधानानुकूला या अभिधाख्या शक्तिरस्ति सा शक्तिरेव लिङ्गर्थः इति तु तेषां पार्थसारथिमिश्राणार्थः नेष्टम् इत्येवम्। खलु स्पष्टमेव उक्तं किल तत्र स्वर्गकामाधिकरणे इति चेत् तत्र विशेषतः व्यवस्थाप्यते तेषाम् आशयः कः इति व्यवस्थाप्यते। इष्टसाधनत्वमेव लिङ्गाद्यर्थः इति पक्षः एव सम्मतः तेषामपि। यथा मण्डनमिश्रैः उक्तं सः पक्षः एव एतेषामप्यभिप्रेतः अस्ति। अत एव न्यायरत्नमालायां यद्यपि शास्त्रदीपिकायां तथा उक्तं तथापि न्यायरत्नमालायां तृतीयप्रकरणे विधिनिर्णयनामके अनेकपक्षदूषणसमये इष्टसाधनत्वं विध्यर्थः इति पक्षे दूषणम् अभिधाय अपि अन्ते न्यायविदां तु इष्टसाधनत्वमेव अभिमतम्। इदमेव हि भगवतो मण्डनमिश्रस्यापि पुंसां नेष्टाभ्युपायत्वात् इत्यादि वदतः अभिमतम् इत्यादि ग्रन्थेन इष्टसाधनत्वं लिङ्गर्थः इति पक्षमेव स्वाभिमतम् आविष्करोति पार्थसारथिः। यद्यपि इदानीम् अस्मिन् प्रकरणे नाम अत्र शास्त्रदीपिकायां तथा उक्तं किमिति शब्दकर्तृकव्यापारः एव तत्र अभिप्रेतः इति। परन्तु न्यायरत्नमालायां विशेषतः तृतीयप्रकरणं कीदृशं किम् इति चेत् विधिनिर्णयनामकमस्ति। विधेर्निर्णयः अत्र क्रियते तादृशप्रकरणे अनेकपक्षदूषणसमये अयम् इत्येवम् अनेके पक्षाः तत्र इति न तस्मिन् प्रकरणे दूष्यन्ते। तत्काले यद्यपि इष्टसाधनत्वं विध्यर्थः इति पक्षे दूषणम् अभिधाय इष्टसाधनत्वं विध्यर्थः इति मण्डनमिश्रपक्षे दूषणम् उक्त्वापि अनन्तरम् अन्ते न्यायविदां तु इष्टसाधनत्वमेव अभिमतम् यदि युक्त्या चिन्त्यते चेत् इष्टसाधनत्वमेव विध्यर्थः इति अभिमतं भवति। इदमेव हि भगवतो मण्डनमिश्रस्यापि अभिप्रेतमस्ति। पुंसां नेष्टाभ्युपायत्वादित्यादि वदतः अभिमतम्। भगवतः मण्डनमिश्रस्यापि इदमेव अभिमतम् इत्येवं तत्र लिखितमस्ति। एतादृशग्रन्थेन नाम एतत् तस्मिन् न्यायरत्नमालायाम् एवं यस्मात् लिखितं तस्मात् अयम् अंशः अस्माभिः ज्ञातुं शक्यते। इदमेव हि भगवतो मण्डनमिश्रस्यापि पुंसान्नेष्टाभ्युपायनत्वात् इति वदतः अभिमतम् इत्यादि ग्रन्थेन इष्टसाधनत्वं लिङ्गर्थः इति पक्षमेव स्वाभिमतम् आविष्करोति पार्थसारथिः। अत एव अर्थवादाधिकरणे हितसाधनत्वावगतिरपि तत्रैव रुचिं जनयन्ती प्रवृत्तिहेतुः स्यात् नान्यथा सा च पुरुषेभ्यः प्रमाद आलस्यादियुक्तेभ्यः कर्म दुःखात्मकं रोचयन्ती गुणकथनमपेक्षते। अवगतसमीहितसाधनभावमपि कर्म अरुचिगोचरं सत् सताम् असतां वा गुणानां कीर्तनात् रोचते तराम् इति सर्वजनीनमेतत् इति शास्त्रदीपिकायाम् इष्टसाधनत्वस्य लिङ्गर्थत्वं प्रतिपादितं पार्थसारथिमिश्रैः। तत्र एवम् अर्थवादाधिकरणे उक्तमस्ति इति शास्त्रदीपिकायाम् अर्थवादाधिकरणे एवं लिखितम्। हितसाधनत्व अवगतिरपि हितसाधनत्वं नाम इष्टसाधनत्वं तादृश इष्टसाधनत्व अवगतिः इष्टसाधनत्वज्ञानम् अपि
तत्रैव रुचिं जनयन्ति प्रवृत्तिहेतुः स्यात् नान्यथा। तत्रैव कर्मण्येव रुचिं जनयन्ति इच्छाम् उत्पादयन्ती सति प्रवृत्तिहेतुः स्यात् अन्यथा न। तत्र इष्टसाधनत्व ज्ञानमपि इच्छोत्पादनद्वारा प्रवृत्तिहेतुर्भवति, अन्यः मार्गो नास्ति इत्येवमर्थः। रुचिशब्दस्य इच्छा इत्यर्थः। रुचिं जनयन्ति तत्रैव कर्मण्येव, कर्मणि रुचिं जनयन्ति नाम कर्मविषयिणीम् इच्छाम् उत्पादयन्ती सति इयम् अवगतिः ज्ञानं प्रवृत्तिहेतुर्भवति, अन्यः मार्गो नास्ति। सा च पुरुषेभ्यः प्रमादालस्यादि युक्तेभ्यः कर्म दुःखात्मकं रोचयन्ती गुणकथनमपेक्षते। इदानीं पुनः इच्छोत्पादनद्वारा इष्टसाधनत्वस्य प्रवृत्तिहेतुत्वम् उक्तम्। तत्रापि प्रमाद आलस्यादि युक्तेभ्यः पुरुषेभ्यः प्रमादाद्वा एवं क्रियते चेत् मम हितं लभ्यते इति जानन्ति, परन्तु प्रमादाद्वा आलस्याद्वा पुरुषाः तत्र कर्मणि न प्रवर्तन्ते इति स्थितिः। किमर्थं तत् कदाचित् दुःखात्मकमस्ति, तत्र बहु अनुष्ठानं कर्तव्यम्, अनुष्ठानसापेक्षम् इत्येवं दुःखात्मकं कर्म रोचयन्ती गुणकथनम् अपेक्षते। तत्र तादृश इच्छोत्पादनार्थम् उत्कटेच्छोत्पादनार्थं गुणकथनम् अपेक्षते। अत्र गुणोऽप्यस्ति, इदमत्यन्तं प्रशस्तम् इत्येवं गुणकथनम् अपेक्षते। सा च हितसाधनत्व अवगतिरपि दुःखात्मकं कर्म रोचयन्ति नाम दुःखात्मके कर्मणि तादृश रुच्युत्पादनार्थं गुणकथनम् अपेक्षते। अवगत समीहित साधन भावमपि कर्म अरुचिगोचरं सत् सताम् असतां वा गुणानां कीर्तनात् रोचते तराम्। अवगत समीहित साधन भावमपि कर्म, समीहित साधन भावः नाम इष्टसाधनत्वम्, समीहितं नाम इष्टं, साधन भावो नाम साधनत्वम्, इष्टसाधनत्वम्। अवगतं समीहित साधनत्वं समीहित साधन भावः अवगतः समीहित साधन भावः यस्य कर्मणः तत् कर्म अवगत समीहित साधन भावम्। नाम यस्य कर्मणः इष्टसाधनत्वम् अवधारितं तद्यत् कर्म इष्टसाधनत्वम् अवधारितं चेदपि अवगत समीहित साधन भावमपि कर्म नाम इष्टसाधनत्वं कर्मण्यवधारितं चेदपि अरुचिगोचरं सत् तत्र इच्छा विषयीभूतं यदि न भवति, अरुचिगोचरं, रुचिः इच्छा, अरुचिः नाम द्वेषः इति वा भवतु, द्वेषविषयीभूतम् इति वा भवतु, अथवा इच्छायां तद् न विषयः इत्येवं वा भवतु, सत् तथा यदि अरुचिगोचरं यथा इच्छाविषयीभूतं यदि नास्ति सताम् असतां वा गुणानां कीर्तनात्। तत्र विद्यमानाः वा गुणाः वा भवन्तु अविद्यमानाः वा गुणाः भवन्तु, गुणाः वा भवन्तु, वायुरेक्षेपिष्ठे इत्यादि विद्यमानाः गुणाः। अनन्तरं अन्यत्र तावत् अविद्यमानः एव गुणः, आग्नेयो वै ब्राह्मणः, ब्राह्मणे अग्निमुखप्रभवत्वम् इत्यादि उच्यते, विद्यमानः एव गुणः कश्चन निरूप्यते। सताम् असतां वा गुणानां कीर्तनात्, विद्यमानानां वा गुणानां कीर्तनं भवतु अविद्यमानानां गुणानां वा कीर्तनं भवतु, येन केनचित् मार्गेण इदं कर्म प्रशस्तम् इति यदि उच्यते तादृशगुणकीर्तनात् रोचते तराम्, तद्यत् कर्म यत्र पूर्वं रुचिः नासीत् तत्कर्म रोचते तरम्, अत्युत्कृष्टतया रोचते, तत्र अत्यन्तम् इच्छा उदेति, उत्कटे इच्छा उदेति इति सर्वजनीनमेतत् सर्वैः अङ्गीक्रियते इति शास्त्रदीपिकायाम् इष्टसाधनत्वस्य लिङ्गर्थत्वं प्रतिपादितं पार्थसारथिमिश्रैः। समीहितसाधनभावमपि कर्म इत्यनेन अत्र सामान्यतः हितसाधनत्वावगतिरपि प्रवृत्तिहेतुः इत्येवम् उक्त्वा इष्टसाधनत्वं लिङ्गर्थः भवति तेमंशः पार्थसारथिमिश्रैः उक्तः। एवं न्यायरत्नमालायामप्युक्तम्, अर्थवादाधिकरणेऽपि तथा पार्थसारथिमिश्रैः शास्त्रदीपिकायां तथा उक्तमस्ति। अत एव एनं मिश्रग्रन्थं ननु सिद्धान्ते भावनीव लिङ्गादिवाच्यः न समीहितसाधनत्वम्, ततश्च कथमयं ग्रन्थसन्दर्भः इत्याक्षिप्य प्रवर्तना लिङ्गादिभिरभिधीयते। प्रवृत्तिहेतुर्धर्मः प्रवर्तना,
न च प्रेक्षापूर्वकारी समीहितसाधनत्वात् अन्यत्र प्रवर्तयितुं शक्यः इत्यर्थात् समीहितसाधनत्वमपि लिङ्गादिना उच्यते इत्याशयात् इति समाधाय तत्र अपरितुष्यन् सोमनाथः अथवा ग्रन्थकारमते इष्टसाधनत्वमेव प्रवर्तन इति न काप्यनुपपत्तिः इत्याह तद्व्याख्याने मयूखमालिकायाम् शास्त्रदीपिकायाः अयं यः ग्रन्थः अस्ति तस्य ग्रन्थस्य व्याख्यानं सोमनाथेन मयूखमालिकायां कृतमस्ति। मयूखमालिका इति अस्य व्याख्याग्रन्थः वर्तते। शास्त्रदीपिकायाः व्याख्याग्रन्थः अस्ति। तत्र पूर्वोक्तस्य शास्त्रदीपिका भागस्य हितसाधनत्वावगतिः इत्यादि भागस्य व्याख्यानम् एवं कृतमस्ति। ननु सिद्धान्ते भावनैव लिङ्गादिवाच्य भावना एव लिङ्गादिवाच्य शब्दभावना एव लिङ्गादिवाच्य शब्दवृत्तिधर्मः अभिधाभावनैव लिङ्गादिवाच्य सिद्धान्ते स्वीक्रियते अतएव शाब्दी भावना इत्यपि उच्यते न समीहितसाधनत्वं सिद्धान्ते इदन्नाभिप्रेतमस्ति। ततश्च कथमयं ग्रन्थसन्दर्भः एवं भवता कथं निरूपयितुं शक्यते मूलकारेण एवं कथं वक्तुं शक्यते इत्येवं शङ्कामुद्भाव्य इत्याक्षिप्य प्रवर्तना लिङ्गादिभिरभिधीयते लिङ्गादिभिः प्रवर्तना अभिधीयते। प्रवर्तना नाम का प्रवृत्तिहेतुर्धर्मः प्रवर्तन प्रवृत्तिहेतुर्धर्मोऽपि विशेषतः कः इति चेत् न च प्रेक्षापूर्वकारी कश्चित् पुरुषः समीहितसाधनत्वात् अन्यत्र प्रवर्तयितुं शक्यः इत्यर्थात् समीहितसाधनत्वमपि लिङ्गादिना उच्यते इत्याशयः। प्रेक्षापूर्वकारी कश्चित् पुरुषः ज्ञात्वा इदमित्थमस्ति इत्येवं यथार्थं ज्ञात्वा कश्चित् अनुष्ठानं करोति प्रेक्षापूर्वकतया किञ्चित् करोति इत्येवं प्रेक्षापूर्वकारी नाम सर्वांशे ज्ञात्वा यः अनुष्ठानं करोति नाम सामान्यतः सामान्यतः उक्तम् इत्येवं परीक्ष्य अर्थं परीक्ष्य तत् तथा अस्ति न वा इत्येवं सर्वम् आलोच्य यः अनुष्ठानादिकं करोति सः समीहितसाधनत्वात् अन्यत्र प्रवर्तयितुं शक्यः। समीहितसाधनत्वं त्यक्त्वा अन्यत्र नाम तत् त्यक्त्वा अन्येन केनचित् सः प्रवर्तयितुं शक्यः नैव शक्यते। नाम समीहितसाधनत्वं ज्ञात्वैव सः प्रवर्तते। प्रेक्षापूर्वकारी पुरुषः समीहितसाधनत्वं ज्ञात्वैव प्रवर्तते अन्यत् किञ्चित् तत्र किमपि नास्ति इति अर्थात् समीहितसाधनत्वमपि लिङ्गादिना उच्यते। अतः इष्टसाधनत्वमपि लिङ्गादिना उच्यते इत्याशयः। पार्थसारथिमिश्राणां पूर्वोक्त शास्त्रदीपिका ग्रन्थेन इष्टसाधनत्वमपि लिङ्गादिना उच्यते इत्याशयः अस्ति इति व्याख्यानं कृतम् इति समाधाय तत्र अपरितुष्यन् सोमनाथः एवम् उक्त्वा तत्र असमाधानं किमर्थम् इति चेत् समीहितसाधनत्वमपि लिङ्गादिना उच्यते इत्युक्तम्। नाम अपिकारेण समीहितसाधनत्वमपि बुध्यते अनन्तरं भावनापि बुध्यते। अतः लिङ्गादिना शब्दवृत्तिधर्मः भावनापि बुध्यते समीहितसाधनत्वमपि बुध्यते अपि शब्दः अस्ति इति तत्र उभयबोधः यदि भवति तर्हि तत्र गौरवं स्यात् शक्तिरेकत्वम् इत्यादि स्यात्। अतः तत्र परितोषो नास्ति समाधानं नास्ति इत्यपरितुष्यन् सोमनाथः अथवा ग्रन्थकारमते अथवा इति पक्षमुक्तवान्। अस्मिन् पक्षे कथं ग्रन्थकारमते इष्टसाधनत्वमेव प्रवर्तन इति न काप्यनुपपत्तिः। यद्यपि तत्र अपि पूर्वमुक्तं समीहितसाधनत्वमपि लिङ्गादिना उच्यते इत्युक्तं तत्र अस्वारस्यमस्ति इति कृत्वा अथवा पक्षमुक्त्वा ग्रन्थकारमते पार्थसारथिमिश्रमते इष्टसाधनत्वमेव प्रवर्तन इत्यपि भवति। एवं कापि अनुपपत्तिर्नास्ति अस्मिन् पक्षे इत्याह तद्व्याख्याने मयूखमालिकायाम् इति सोमनाथेन मयूखमालिकायाम् एवं शास्त्रदीपिकायाः अर्थवादाधिकरणग्रन्थः व्याख्यातः अस्ति। इष्टसाधनत्वमेव लिङ्गाद्यर्थः इति मतमेव पार्थसारथिसम्मतम् इति स्पष्टमेव अनेनाप्यवगम्यते। पार्थसारथिमिश्राणाम् इष्टसाधनत्वमेव लिङ्गाद्यर्थः इत्यभिप्रेतमस्ति इति। परन्तु शक्तिः प्रवर्तना इति पक्षस्यापि निराकर्तव्यत्वात् सोऽप्यत्र मिश्रैः प्रतिपादितत्वात् प्रदर्शितः ग्रन्थकृतः। तत्र तर्हि पार्थसारथिमिश्राणाम् इष्टसाधनत्वमेव विध्यर्थः इत्यदि अभिप्रेतम् तर्हि अत्र पूज्यपादैः अर्थभावनाभिधानानुकूलायाः लिङ्गादिनिष्ठशक्तेः अभिधाख्यायाः प्रवर्तनात्वेन रूपेण
लिङ्गाच्चत्वं परिकल्प्य इति तु पार्थसारथिः इति कथं लिखितुं शक्यते? पार्थसारथिमिश्राणामेव अभिप्रायः एव नास्ति किल? तर्हि पूज्यपादैः पार्थसारथिः एवमस्ति इति कथं लिखितुं शक्यते इति चेत् अत्र उच्यते शक्तिः प्रवर्तना इति पक्षस्यापि निराकर्तव्यत्वात्। रहस्ये ये ये प्राचीनाः पक्षाः वर्तन्ते तेषां सर्वेषामपि निराकरणं कर्तव्यमस्ति। वस्तुतः सिद्धान्तः कः इति सः प्रतिपादनीयः अस्ति। अतः शक्तिः प्रवर्तना इति यः पक्षः सोऽपि निराकर्तव्यः अस्ति इति सोऽप्यत्र मिश्रैः प्रतिपादितत्वात्। सः पक्षः अपि षष्ठाद्यधिकरणे स्वर्गकामाधिकरणे मिश्रैः कण्ठतः एव अयं पक्षः उद्धृतः अस्ति। सप्तकर्तृकस्य अर्थप्रतिपादनरूपस्य व्यापारस्य प्रवर्तनारूपत्वं सम्पादयितुं कण्ठतः उक्तमस्ति। अतः सोऽप्यत्र मिश्रैः प्रतिपादितत्वात् अत्र नाम शास्त्रदीपिकायां स्वर्गकामाधिकरणे पार्थसारथिमिश्रैः अयमपि पक्षः प्रतिपादितः अस्ति इति कृत्वा यद्यपि पार्थसारथिमिश्राणां सः पक्षः न अभिप्रेतः तथापि तैः ग्रन्थे सिद्धान्ते सः पक्षः उल्लिखितः इति कृत्वा पार्थसारथिमिश्रग्रन्थे उल्लिख्यमानत्वादेव पार्थसारथिमिश्रैः एवमप्युक्तम् इत्येवम् अभिप्रायेण रहस्ये तथा निरूपणे कृतमित्येवं प्रतिपादितत्वात् ग्रन्थकृता अत्र पार्थसारथिमिश्रमतत्वेन अयं पक्षः प्रदर्शितः। तदेतत् सर्वम् अभिव्यज्यते इति तु पार्थसारथिः इति तुशब्देन इति बोध्यम्। वस्तुतः पार्थसारथिमिश्रस्य एवं पक्षो नास्ति, परन्तु तदीयग्रन्थे क्वचित् इष्टसाधनम् तादृशशब्दवृत्तिव्यापारः एव प्रवर्तना इत्येवम् अंशः अपि कण्ठतः उल्लिखितः अस्ति सिद्धान्ते। तस्मात् अयमपि पक्षः पार्थसारथिमिश्रैरुल्लिखितः इति कृत्वा अत्र तस्यापि पक्षस्य खण्डनीयत्वात् पार्थसारथिमिश्रमतत्वेन अत्र उल्लेखः कृतः इत्येवं तुशब्देन अयं सर्वोऽपि अंशः अत्र द्योतितो भवति इत्यर्थः। तत्र उच्यते मण्डनमिश्र पार्थसारथिमिश्रमत खण्डनम् इत्यपि तेषां मतस्य निरूपणं पूर्वं कृतम्, इदानीं खण्डनमभिधीयते। वस्तुतस्तु इष्टसाधनत्व कृतिसाध्यत्वयोः विनिगमना विरहः तथात्वेव लोकेऽपि तस्यैव तथात्वापत्तेः तार्किकमतोक्तदूषणापत्तिः। प्रथमतः मण्डनमिश्रमतमासीत् तस्य खण्डनम् उच्यते। इष्टसाधनत्वं विध्यर्थः इति तैः उक्तम्। इष्टसाधनत्वं विध्यर्थः इति उच्यते प्रवृत्त्यनुकूलव्यापारत्वम् इष्टसाधनत्वस्य अस्ति इत्युक्तम्। सत्यम्। प्रवृत्त्यनुकूलव्यापारत्वं यथा इष्टसाधनत्वस्य अस्ति तथा कृतिसाध्यत्वस्याप्यस्ति। तर्हि विनिगमनविरहः प्रवृत्त्यनुकूलव्यापारत्वम् इष्टसाधनत्वे कल्पनीयं वा कृतिसाध्यत्वे कल्पनीयं वा इत्यत्र विनिगमनविरहः। अतः इष्टसाधनत्व कृतिसाध्यत्वयोर्विनिगमनविरहः। तथात्वेव लोकेऽपि तस्यैव तथात्वापत्तेः। अस्तु विनिगमकं किञ्चित् लभ्यते, इष्टसाधनत्वे एव शक्तिः इति विनिगमकं किञ्चित् लभ्यते, तथात्वेव अङ्गीक्रियते चेदपि विनिगमकम् वक्तुं शक्यते। विधिः अस्ति चेत् विधिना प्रवृत्तिः सम्पादनीया इत्यंशस्तु स्पष्टः एव अस्ति। प्रवृत्तिः इष्टं विना इष्टसाधनत्व अवधारणं विना न भवति, कृतिसाध्यत्व अवधारणं विनापि न भवति इत्यंशद्वयमपि स्पष्टम्, द्वयमप्यपेक्षते। अस्तु चेदपि अनयोः कतरः ग्राह्यः इति जिज्ञासायाम् इष्टसाधनत्वमेव ग्राह्यमिति विनिगमकं वक्तुं शक्यते। कथम् इति चेत् कृतिसाध्यत्वस्थले सामान्यतः अयम् अंशः सर्वैः ज्ञायते एव। या काचन सामान्यतः चेष्टा भवति चेत् यागादिचेष्टा विशेषः कृत्या साधयितुं शक्यते इति ज्ञायते, तत् विधिना बोधनीयः। विधिना तु सः अंशः बोधनीयः यः लोकतः न अवधारितः। यागादीनाम् इष्टसाधनत्वं लोकतः तथा नावधारितं, स्वर्गादिसाधनत्वम् इति कृत्वा कृतिसाध्यत्वं तु लोकतः अप्यवधारयितुं शक्यते, इष्टसाधनत्वं तु लोकतः अवधारणं न सम्भवति। स्वर्गादिसाधनत्वं लोकतस्तु न ज्ञायते किल, अतः अनेनैव ज्ञातव्यम् इति कृत्वा लोकतः अवधारयितुं शक्यं कृतिसाध्यत्वं वक्तव्यं वा यल्लोकतः नावधार्यते तादृशः अंशः वक्तव्यो वा। यद्यपि उभयोः प्रवृत्त्यनुकूलत्वम् अस्ति एव, प्रवृत्त्यनुकूलव्यापारत्वम् उभयोः अस्ति, तथापि कः अत्र ग्राह्यः इति जिज्ञासायाम्
इष्टसाधनत्वमेव पर्यवस्यति। यतोहि कृतिसाध्यत्वं पूर्वोक्तरीत्या लोकतः अपि ज्ञातुं शक्यते। अतः तत्र गृहीतमेव अस्ति इष्टसाधनत्वं परं यावत्पर्यन्तं फलविशेषः ज्ञायते इष्टसाधनत्वादिबोधार्थः सम्यक् न भवति। अतः इष्टसाधनत्वानुरोधेनैव विशुद्धिदधिकरणे फलादिकल्पना इत्यपि वक्तुं शक्यते। तस्मात् इष्टसाधनत्वमेव विशेषतः तत्र अपेक्षते इत्येवं निश्चेतुं शक्यते इति उक्त्वा विनिगमकं किञ्चिदुच्यते। विनिगमनाविरहः आपादितः। तत्र यदि विनिगमकं किञ्चिदुच्यते तथात्वेव इष्टसाधनत्वे यदि युष्माभिः शक्तिः स्वीक्रियते तथात्वेव लोकेऽपि तस्यैव तथात्वापत्तेः। तर्हि वैदिकस्थले इष्टसाधनत्वं लिङ्गर्थः, लौकिकस्थले पुरुषाशयलिङ्गर्थः इति यदि उच्यते शक्तिनेकत्वं स्यात्, गौरवं स्यात्। तादृशगौरवपरिहाराय भवता किं वक्तव्यं? लोकेऽपि इष्टसाधनत्वमेव लिङ्गर्थः इति वक्तव्यम्। तथात्वेव नाम इष्टसाधनत्वस्यैव लिङ्गर्थत्वे विनिगमकं किञ्चित् लभ्यते इति कृत्वा अङ्गीकारे लोकेऽपि तस्यैव तथात्वापत्तेः, इष्टसाधनत्वस्यैव लिङ्गर्थत्वापत्तेः, तथात्वापत्तेर्नाम लिङ्गर्थत्वापत्तेः तार्किकमतोक्तदूषणापत्तिः। तार्किकमते यद्दूषणमुक्तम् अनेके कार्यकारणभावाः भवन्ति इत्येवं दूषणमुक्तं कृतिसाध्यत्वादिकमादाय उक्तम्। अस्तु, तदुत्तरकाले ताकवर्तमानतादशायां चैत्रः पचेत् इति लिङन्तप्रयोगः आपादितः। एतत् सर्वं यद्यत् दूषणमस्ति तत्सर्वं दूषणम् अस्मिन् मते आपतेत्। तार्किकमतो दूषणापत्तिः। स्वतः प्रथमतः विनिगमनाविरहः इति दोषः अस्ति। विनिगमनाविरहः वारणं क्रियते चेत्, विनिगमनाविरहस्य वारणं क्रियते चेदपि तार्किकमते यानि दूषणान्युक्तानि तानि पुनः अत्र भवन्त्येव इत्यभिप्रायः। शक्तिप्रवर्तनावादिमतेऽपि उक्तशक्तेः संख्याभिधान अनुकूलशक्त्या लिङ्त्वादिनैव वा विनिगमनाविरहस्तदवस्थः एव। शक्तिप्रवर्तनावादिमते इति नाम शक्तिः प्रवर्तना इति यत् पार्थसारथि मिश्राणां मतमुक्तम्, तस्मिन् मतेऽपि दूषणमुच्यते। उक्तशक्तेः संख्याभिधान अनुकूलशक्त्या सह विनिगमनाविरहः। किम् अर्थभावनाभिधानानुकूला शक्तिर्ग्राह्या वा संख्याभिधान अनुकूला शक्तिर्ग्राह्या वा इति विनिगमनाविरहः। यतोहि लिङ् पदेन संख्या अपि बुध्यते, अर्थभावना अपि बुध्यते। तत्र संख्या अभिधा ग्राह्या वा अर्थभावना सम्बन्धिनी अभिधा ग्राह्या वा विनिगमनाविरहः। अर्थसम्बन्धिनी अभिधा इत्येव कथं वक्तुं शक्यते? संख्याभिधा शक्तिरपि अस्ति एव तत्र इति विनिगमनाविरहः। अथवा लिङ्त्वादिनैव वा विनिगमनाविरहस्तदवस्थः एव। अस्तु, संख्याभिधान अनुकूल इत्यत्र संख्या भिद्यते। कदाचित् राजपुरोहितौ सायुज्यकामो यजेयाताम् इति द्वित्वसंख्या अस्ति। कदाचित् यजेत स्वर्गकामः इति एकत्वसंख्या बुध्यते। कदाचित् तत्र बहुवचनम् उपेयुः इत्यादौ बहुवचनमपि तत्र श्रूयते। तर्हि बहुत्वमपि कदाचित् संख्या भवति। अतः संख्याभिधानानुकूला एका शक्तिर्नास्ति। एकत्वशक्तिः अन्या, द्वित्वशक्तिरन्या, बहुत्वशक्तिरन्या इति कृत्वा अनेकाः शक्तयः वर्तन्ते इति कृत्वा तद् तादृशशक्तिभिः सह अर्थभावनाभिधानानुकूलशक्तेः विनिगमनाविरहः वक्तुं न शक्यते। अर्थभावनाभिधानशक्ति एका एव। उपेयुः इति वा भवतु, अनन्तरं एतत् अवहन्ति इति एकवचनस्थले वा भवतु, यजेयातामिति द्विवचनस्थले वा भवतु, सर्वत्र अर्थभावनाभिधानानुकूलशक्तिरेका एव। संख्याभिधानानुकूलशक्तिः परं भिद्यते। एकत्र एकत्वानुकूला शक्ति, एकत्वबोधानुकूला शक्तिः, अपरत्र द्वित्वबोधानुकूला शक्तिः, अन्यत्र बहुत्वबोधानुकूला शक्तिरित्येवं संख्याभिधानानुकूला शक्तिः तत्र तत्र भिद्यते। अर्थभावनाभिधानानुकूला शक्तिरेका एव। तर्हि ताभिः शक्तिभिः सह अर्थभावनाभिधानानुकूला शक्तेः व्यापिकायाः कथं विनिगमनाविरहः आपादयितुं शक्यते इति यदि अस्वारस्यं चिन्त्यते, अतः द्वितीयपक्षः उक्तः लिङ्त्वादिनैव वा। सर्वत्र लिङ् वृत्ति शक्तिः अत्र उक्ता अस्ति, तत्र लिङ्त्वमेव अस्ति। अतः अर्थभावनाभिधानानुकूला शक्तिः ग्राह्या वा लिङ्त्वं ग्राह्यं वा इत्यत्र पुनः विनिगमनाविरहः अस्ति इत्येवम्।
यतोहि लिङ् तत्तु सर्वत्र एकमेव अस्ति। सङ्ख्याभिधानानुकूलशक्तिः यथा तत्र तत्र भिद्यते, तद्वत् लिङ्त्वं भिद्यते इति नास्ति। उपेयुः इति वा भवतु, अवहन्ति इति वा भवतु, यजे याताम् इति वा भवतु, सर्वत्र लिङ्त्वमस्ति। लिङ्त्वमित्युपलक्षणं, लिङ्त्वं लेट्त्वम् इत्येवं रीत्या तत्र तादृशपदत्वं तत्र अभिप्रेतमस्ति। इति कृत्वा तेन सह आदिशब्देन अन्यदपि एवं स्वीकर्तुं शक्यते इति। आख्यातत्वम् इति वा स्वीक्रियताम् इति विनिगमनाविरह। आख्यातत्वं नाम लिङ्समभिव्याहृत आख्या एवं रीत्या उक्त्वा तेन सह विनिगमनाविरहस्तदवस्थः एव। अतः अत्र विनिगमकं किञ्चित् नोपलभ्यते। पार्थसारथिमिश्रमते विनिगमनाविरहः अस्ति इत्येवं मतद्वयेऽपि दूषणमुक्तम्। लिङ्त्वादिनैव वा विनिगमनाविरहः इत्यत्र आदिशब्देन एतत् स्वीकर्तुं शक्यते। लेट्त्वं लोट्त्वम् इत्यादिकमपि स्वीकर्तुं शक्यते। अत्र पुनः प्रश्नस्य अर्थभावनाभिधानानुकूला शक्तिः सर्वत्र अस्ति, सङ्ख्याभिधानानुकूला शक्तिः तत्र तत्र भिद्यते। सर्वत्र अस्ति नाम पूर्वम् एका सर्वत्र आसीत्, सर्वेषु आख्यातेषु अर्थभावनाभिधानानुकूला शक्तिः एका एव सर्वत्र आसीत्, परन्तु सङ्ख्याभिधानानुकूला शक्तिः तत्र तत्र भिद्यते। अतः सङ्ख्याभिधानानुकूलशक्त्या सह विनिगमनाविरहः न भवति इति निरूपितम्। परन्तु अत्र लिङ्त्वादिनैव इत्यस्मिन् स्थले लिङ्त्वमपि सर्वत्र नास्ति। किमर्थमिति चेत् कदाचित् व्रीहिनवहन्ति इति लट्लकारः श्रूयते, तस्य लेट्त्वं प्रकल्प्य विचारः क्रियते, तत्र लिङ्त्वं नास्ति, अर्थभावनाभिधानानुकूला शक्तिरस्ति। तर्हि लिङ्त्वम् अपि कदाचित् एतद् भविष्यति, व्यभिचरितं भविष्यति, कदाचित् भवति कदाचित् न भवति इत्येवम्। अनन्तरं लोट्त्वमपि तथा, लेट्त्वमपि तथा। तर्हि परन्तु अर्थभावनाभिधानानुकूला शक्तिः आख्याते सर्वत्र अस्ति एव इति कृत्वा लिङ्क्त्वादिनापि युष्माभिः कथं विनिगमनाविरहः वक्तुं शक्यते। व्यापकम् एकमादायैव यदि कार्यमुपपादयितुं शक्यते, व्याप्यम् अनेकं स्वीकृत्य व्यापकेन सह तत्र कथं विनिगमनाविरहः सम्पादयितुं शक्यते इति प्रश्नः स्यात् अस्मिन् पक्षे। अतः लिङ्क्त्वम् अत्र कथं स्वीकृतं, विनिगमनाविरह आपादनकाले लिङ्क्त्वं कथं स्वीकृतम् इति प्रश्नः स्यात्। तत्र एवं वक्तव्यम्, अर्थभावनाभिधानानुकूला शक्तिः एव यदि विधिः, सा च अर्थभावनाभिधानानुकूला शक्तिः सर्वत्र अस्ति। चैत्रः पचति इत्यत्राप्यस्ते अर्थभावनाभिधानानुकूलशक्तिः, चैत्रः पचति इत्यस्मिन्नपि स्थले अस्ति। अनन्तरं तत्र अन्यत्रापि सर्वत्र तद् सामान्यतः यत्किञ्चित् भवन्तः स्वीकुर्वन्तु तत्र सर्वत्र वर्तते, तस्याः लिङ्वाच्यत्वं प्रकल्प्यते इत्युच्यते। नाम सा सर्वत्र अस्ति, लिङ्वाच्यत्वं प्रकल्प्यते इति तत्र व्यापकीभूतं तद् भविष्यति। नाम चैत्रः पचति इत्यस्मिन्नपि स्थले अर्थभावनाभिधानानुकूला शक्तिः पदे तादृश आख्याते अस्ति, परन्तु तत्र एतत् पदं नास्ति इत्येवं रीत्या तत्र श्रमस्य, नाम श्रमः कः, पदं नास्ति, अतः तस्याः बोधो भवति। किम् अत्र बोधः आपाद्यते वा? बोधः आपादयितुं न शक्यते। किमर्थं? पदमस्ति चेत् तस्य पदार्थस्य बोधः स्यादित्येवं वक्तव्यम्। अत्र पदमेव नास्ति, पदमेव नास्ति, किं पदं, लिङ्क् पदं नास्ति इति कृत्वा तस्याः शक्तेः भावनायाः, शाब्दभावनायाः बोधः न भवति इत्यपि वारयितुं शक्यते किल। अत्र व्यभिचारं किं, कः दोषः? व्यापकीभूत अर्थभावना अभिधानानुकूलशक्तिः भवतु, चैत्रः पचति इत्यत्रापि सा भावना भवतु, कश्रमः, तस्याः बोधस्तु न भवति। सा अस्ति एव, पदे अस्ति एव, बोधः न भवति। किमर्थं? तत्र लिङ् पदं नास्ति। वाचकं पदमस्ति चेदेव बोधः भवति, वाचकं पदं नास्ति चेत् बोधः कथं भवति इति प्रश्नः स्यात्। तत्र निष्कर्षः कर्तव्यः, अर्थभावनाभिधानानुकूला या काचन शक्तिर्वा अथवा लिङ्निष्ठा शक्तिर्वा, अन्यथा
अन्यथा किं स्यात् तस्याः तत्र विद्यमानत्वे सा शक्तिः तत्रापि आख्यात अर्थभावनाभिधानानुकूला शक्तिः अत्रापि वर्तते। क्व वर्तते इति चेत् पचति इत्यस्मिन्नपि स्थले वर्तते। तस्याः बोधः न भवति सत्यं। लिङ् पदं नास्ति इति कृत्वा तस्याः बोधो न भवति। परन्तु अनुमातुं शक्यते। भवता किमुक्तम्? आख्यातनिष्ठा या अर्थभावनाभिधानानुकूला शक्तिः सैव शब्दभावना इति यदि उच्यते तर्हि वायुर्वैक्षेपिष्ठ वायुमेव स्वेन भागधेयेनोपधावति इत्यस्मिन्नपि स्थले तत्र आख्यातमस्ति, अर्थभावना बुध्यते। तत्रापि प्रवर्तन इत्येवं किञ्चित् स्यात्। प्रवर्तना अस्ति इति बोधः पदानुरोधेन मास्तु। भवता पूर्वं प्रतिज्ञातं किल, तदनुरोधेन तत्र अर्थभावनायाः बोधः अस्ति। बोधः अस्ति इति कृत्वा मया किम् उन्नीयते? तस्मिन् पदे आख्याते शक्तिरस्ति इत्युन्नीयते। सा शक्तिरेव प्रवर्तना अस्ति भवतां। तर्हि अस्मिन्नपि शब्दे प्रवर्तना अस्ति, अस्मिन्नपि उपधावति इत्यस्मिन्नपि पदे प्रवर्तना अस्ति। तत्रापि शाब्दीभावना अस्ति इति व्यवहारः स्यात्। तथा तु व्यवहारो नास्ति। अतः भवता सङ्कोचः कर्तव्यः। न अस्माभिः शाब्दभावनायाः बोधः आपाद्यते, पदेन बोधः न आपाद्यते, अस्माभिरापादयितुमेव न शक्यते। किमर्थं? पदमेव नास्ति भवदुक्तरीत्या। तथापि तद् अनुमातुं शक्यते। तर्हि उपधावति इत्यादिषु स्थलेषु अपि प्रवर्तना तस्मिन् पदे अस्ति, तत्रापि शाब्दभावना वर्तते इत्येवम् अनुमानेन तदुन्नयनं स्यात्। एतत् पदं तादृश शाब्दभावनावत् आख्यात अभिधानानुकूल शक्तिमत्वात्, आख्यात वाचकत्वात्, नाम अर्थभावना वाचकत्वात्, आख्यात इति न अर्थभावना वाचकत्वात्। यत्र यत्र अर्थभावना वाचकत्वमस्ति तत्र अर्थभावनाभिधानानुकूला शक्तिर्भवत्येव। तर्हि अर्थभावनाभिधानानुकूलशक्तिरेव भवतां शब्दभावना। तर्हि अस्मिन्नप्याख्याते शब्दभावना अस्ति इत्यनुमानं स्यात्। तथा च व्यवहारः लोके नास्ति, अयं प्रमाणान्तरेण बाधितः अस्ति। विधिवाक्यस्थले एव अर्थभावना, नाम तादृशशब्दभावना कल्पनीया, प्रवर्तना कल्पनीया। भवदुक्ता प्रवर्तना अन्यस्मिन् अपि पदे भवति इत्यतिप्रसक्तिरापाद्यते। बोधः नापाद्यते, अतिप्रसक्तिरापाद्यते। अतः भवतापि किं कर्तव्यम्? अर्थभावनाभिधानानुकूला या काचन शक्तिर्न, अपि तु लिङ्निष्ठा शक्तिरित्येव भवता वक्तव्यं भविष्यति। अत एव पूर्वं निरूपणकालेपि अर्थभावनाभिधानानुकूलायाः लिङ्गादिनिष्ठशक्तेः इति मूले एव लिङ्गादिनिष्ठत्वं शक्तेः उपरि विशेषतः उक्तमेव अस्ति इति। अतः लिङ्गादिनिष्ठशक्तिः इत्येव भवता वक्तव्यं। लिङ्गादिनिष्ठाया अर्थभावनाभिधानानुकूला शक्तिः इत्येवं वक्तव्यम्। तस्याः शक्तेः लिङ्त्वेन सह विनिगमनाविरहः अस्ति। तर्हि इदानीं भवतामपि अनुगमः नास्ति। अर्थभावनाभिधानानुकूलाय लिङ्गादिनिष्ठा शक्तिः क्वचित्, अर्थभावनाभिधानानुकूलाय लेडादिनिष्ठा शक्तिः क्वचित्, अर्थभावनाभिधानानुकूलाय लोडादिनिष्ठा शक्तिः क्वचित् इत्येवं भवतापि अननुगमः, भवतां मतेऽप्यननुगमः अस्ति। तर्हि भवतां यत् पक्षत्रयं लिङ्निष्ठा शक्तिः, लेट् निष्ठा शक्तिः, लोट् निष्ठा शक्तिः, तत्र लिङ्निष्ठशक्तेः लिङ्त्वेन सह विनिगमनाविरहः, लोड् निष्ठशक्तेः लोड्त्वेन सह विनिगमनाविरहः, लेट् निष्ठशक्तेः लेट्त्वेन सह विनिगमनाविरहः अस्त्येव इत्येवं प्रत्येकं विनिगमनाविरहः अत्र आपाद्यमानः अस्ति। अतः अर्थभावनाभिधानानुकूला शक्तिः एका सर्वत्र अस्ति। तस्य लिङ्त्वादि न्यूनवृत्तिपदार्थेन सह, लिङ्त्वं केवलं लिङ्गेव अस्ति, लेट् इत्यत्र नास्ति। लेट् इत्यस्मिन् स्थलेपि अर्थभावना शाब्दभावना बुध्यते। तर्हि तत्र व्याप्येन लिङ्त्वेन, न्यूनवृत्तिलिङ्त्वेन अर्थभावनाभिधानानुकूलशक्तेः व्यापकीभूतायाः विनिगमनविरहः कथम् आपादयितुं शक्यते इति प्रश्नः गतः। अयं प्रश्नः न समीचीनः। यतोहि भवतापि लिङ्निष्ठा शक्तिः इत्येव वक्तव्यं स्यात्। लिङ्निष्ठाया अर्थभावनाभिधानानुकूला शक्तिः इत्येव वक्तव्यं स्यात्। तथा सति लिङ्क्त्वादिना तत्र विनिगमनाविरहः अस्त्येव इत्येवम्।
तत्रापि पुनः एतत् सम्भाव्यते किमिति चेत् न लिङ्क्त्वम् इति व्यापकमस्ति क्षन्तव्यः व्यापकमिति लिङ्क्त्वमिति लघुभूतः धर्मः अस्ति लिङ्निष्ठ अर्थभावनाभिधानानुकूला शक्तिः इति एतद् गुरुभूत अस्ति अतः लिङ्क्त्वमित्येव भवतु वयं तं पक्षं त्यजामः शक्ति इति पक्षं त्यजामः लिङ्क्त्वमित्येव भवतु यदिदानीं विनिगमनविरहस्थले भवता आनीतं लिङ्क्त्वमिति शक्तिः इति पूर्वं पक्षः आसीत् तादृशशक्त्या सह विनिगमनविरहप्रदर्शनार्थं लिङ्क्त्वम् आनीतं तादृशलिङ्क्त्वं विनिगमनविरहसम्पादकं भवति वा इति अस्माभिरिदानीं निरूपितं भवति इति यतोहि तैः अपि लिङ्निष्ठ अर्थभावनाभिधानानुकूलशक्तिः इत्येव वक्तव्यं भवति अन्यथा तत्र अतिप्रसक्तिः पूर्वमेव प्रदर्शिता पचते इत्यादौ अपि अथवा उपधावति इत्यादौ अपि प्रवर्तन अस्ति इत्यनुमानं स्यात् तथा तु लोकविरुद्धम् अस्ति इत्येव अतः तैः अपि सङ्कोचः अङ्गीकार्यः इति लिङ्निष्ठत्वं शक्नोदेयं तथा सति लिङ्निष्ठशक्तेः लिङ्क्त्वेन सह विनिगमनविरहः अस्ति यतोहि तत्र समनीयतत्वमस्ति लेट्निष्ठशक्तेः लेट्त्वेन सह विनिगमनविरहः इत्येवं प्रत्येकं विनिगमनविरहः भवति इति उक्तम् अस्माभिः तत्काले अपरः प्रश्नः आयाति कश्चिदेवं ब्रूयात् मीमांसकस्य उपरि एव भवता विनिगमनविरहापादनकाले लिङ्क् मीमांसकस्य उपरि नाम नवीनानाम् उपरि येन विनिगमनविरहः आपादितः पूज्यपादमते भवता लिङ्क्त्वम् आनीतं विनिगमनविरहसम्पादनार्थं शक्त्या सह विनिगमनविरह लिङ्क्त्वेन सह भवति इति वक्तुं लिङ्क्त्वम् आनीतं तर्हि प्राचीनपक्षापेक्षया लिङ्क्त्वमेव लघुभूतमस्ति किमर्थं प्राचीनपक्षे कथं वक्तव्यं भवति अर्थभावनाभिधानानुकूल एतन्निष्ठा लिङ्निष्ठा शक्तिः इति वक्तव्यं भवति तदपेक्षया लिङ्क्त्वम् इति लघुभूतः धर्मः अस्ति किल तस्मात् लिङ्क्त्वमेव शक्यता लिङ्क्त्वमेव किं भवतु प्रवर्तना भवतु इत्येवं किं स्यात् विनिगमनविरहः एव न भवति विनिगमकमेव लब्धं प्राचीनपक्षापेक्षया प्राचीनपक्षे दूषणं वक्तुं पूज्यपादैः गतं तत्र विनिगमनविरहः आपादितः विनिगमनविरहापादनकाले यद् आनीतं लिङ्क्त्वं तदेव भवतु लघुभूतमस्ति भवता यद् उक्तं तदेव लघुभूतमस्ति तदेव भवतु इत्येवं प्रश्नः आयाति तत् यदि एवम् उच्यते तर्हि क्लिप्तेन विनिगमनविरहे इत्येवम् अग्रे ग्रन्थः न गच्छति अतः अत्र कथं लिङ्क्त्वमेव भवतु इति कश्चित् पूर्वपक्षः स्यात् अथवा कश्चन पक्षः स्यात् अथवा पार्थसारथिमिश्रमतानुयायिनः अस्तु वयं शक्तिपक्षं त्यजामः लिङ्क्त्वमेव भवतु भवदुक्तं तु न सिद्ध्यति अलौकिकः धर्मः न कल्पनीयः इत्येव अस्माकम् अभिप्रायः भवता विनिगमनविरहम् आपाद्य अलौकिकधर्मपर्यन्तं गम्यते शक्तिः इत्यत्र विनिगमनविरहः अस्ति इत्येवम् उच्यते चेत् भवतु भवता यद् विनिगमनविरह आपादनार्थम् आनीतं लिङ्क्त्वं तदेव लघुभूतमस्ति तदेव अहं स्वीकरोमि प्रवर्तनात्वेन लिङ्क्त्वमेव शक्यम् इति अहं स्वीकरोमि इदानीं श्रमः नास्ति इत्येवं तादृश गुरुभूतशक्तिर्ग्राही इत्यादि नास्ति शक्तिपक्षमहं त्यजामि लिङ्क्त्वम् इति स्वीकरोमि अतः लिङ्क्त्वं लेट्त्वं लोट्त्वम् इत्येतेषु त्रिषु किमस्ति प्रवर्तनात्वम् अस्माभिः कल्प्यते लिङ्वाच्यत्वञ्च कल्प्यते लिङ्लोट् इत्यादि वाच्यत्वञ्च कल्प्यते भवतु एवं पक्षः भवतु इत्येवं प्रश्नः स्यात् लिङ्क्त्वमेव किं भवतु एतत् किम् उच्यते प्रवर्तनात्वेन प्रवर्तना भवतु शक्त्यपेक्षया तादृश लिङ्निष्ठ अर्थभावनाभिधानानुकूलशक्तिः इत्याद्यपेक्षया लिङ्क्त्वं लघुभूतमस्ति इत्येवं तत्रैव प्रवर्तनात्वं प्रकल्प्य लिङ्वाच्यत्वं कल्पयामः इत्येवं प्रश्नः भवितुमर्हति विनिगमनविरहः इदानीं नास्ति शक्तिपक्षं त्यक्त्वा लिङ्क्त्व एव इति वक्तुं शक्यते तर्हि अलौकिकः धर्मः इति न सिद्धं भवति तत्र एवं वक्तव्यं लिङ्क्त्वम् इति वस्तुतः पदार्थः नास्ति अयं कल्पितः पदार्थः अस्ति लिङ् लोट् लट् लिट् इत्यादि पदार्थाः सर्वेपि कल्पिताः वस्तुतन्त्रे एते न वर्तन्ते अयं शब्दः एव नास्ति तत्र प्रक्रियाव्युत्पादनार्थं कल्पिताः एते पदार्थाः एवं वैयाकरणानामपि इदम् अभिप्रेतमस्ति किमर्थमिति चेत् यदि यत्र पाणिनीयव्याकरणानुरोधेन लिङ्क्त्वम् इति स्यात्
अन्यत्र जैनादिव्याकरणादि अनुरोधेन तत्र लिङ्क्तुमिति नास्त्येव, ते अन्यथैव वदन्ति। संस्कृतभाषायामेव लिङ्क्तुम् इत्यादि व्यवहारः नास्ति, अन्यदेव किञ्चित् वदन्ति इत्येवम्। अतः तत्र लिङ्क्तुमिति कल्पितः एव धर्मः अस्ति। तर्हि भवता लिङ्क्तुम् आदाय मन्मते इदं वक्तुं शक्यते, यतोहि अयं प्रक्रियाव्युत्पत्त्यर्थं कल्पितः धर्मः वस्तुतन्त्रे नास्ति इत्येव अर्थः। वस्तुतन्त्रे लिङ्क्तुम् इति नास्त्येव, प्रक्रियाव्युत्पादनार्थं कल्पितः धर्मः अस्ति। सत्यं। तर्हि किं वक्तव्यं? लिङ्क्तुम् इति त्यक्त्वा तत्तत् प्रत्ययत्वम् इति वक्तव्यं। नाम तिप्त्वम् इत्येवं वक्तव्यं। नाम तत्र आदेशः तत्त्वम् इत्येवं किञ्चित् वक्तव्यं। सम्यगस्ति। तत् शक्त्यपेक्षया लघुभूतम् अस्ति। सम्यगस्ति। परन्तु कश्चमः तत्र पुनः सर्वास् एतद्वर्तते, किमस्ति, टिप् तस् झि इत्येवं बहु किञ्चिदस्ति इति कृत्वा तत्र पुनः विनिगमनाविरहः भवति। तदादाय विनिगमनाविरहः तत्त्वम् अङ्गीकर्तव्यम्, एतत् अङ्गीकर्तव्यम् इत्येवं विनिगमनाविरहः भवत्येव तदादाय। अतः लिङ्निष्ठा इत्यपि इदानीं गतं। लिङ् इति कल्पितः पदार्थः वस्तुतः। तत् एतेषां नवानां प्रत्ययानाम् अनुगमार्थं लिङ् इत्युच्यते। स्थलविशेषे नवानां प्रत्ययानाम् अनुगमार्थं लिङ् इत्युच्यते। तत्र श्रूयमाणः एव प्रत्ययः वाचकः इति मतं। नाम तादृशलिङ् इत्यादि वाचकमिति न, श्रूयमाणः एव प्रत्ययः वाचकः इति मतं। तस्मात् लिङ्निष्ठ इत्यादि भवता वक्तुमेव न शक्यते, अपि तु तनिष्ठ अर्थभावनाभिधानानुकूलशक्तिः इति तस्य तत्त्वेन सह विनिगमनाविरहः इत्येवं किञ्चित् भविष्यति। इदं सर्वं तत्त्वमित्येव स्वीक्रियतामिति चेत् पुनः अन्येन सह तत्र अनेके प्रत्ययाः वर्तन्ते इति कृत्वा अनेकेषु प्रवर्तनात्वं कल्पनीयमिति गौरवमस्ति अस्मिन् मते। यद्यपि तत्त्वम् एवं तत्र टिप् तस् झि इत्यादि यद्यद्वर्तते, यद्यत् लिङ् प्रत्ययस्थले श्रूयते, यद्यत् लट् लकार नाम लेट् लकारस्य लट् लकाररूपमेव भवति, अवहन्ति इति विधिः अस्ति, तत्र तित्वमस्ति। तत्र पुनः अनेकेषु तित्वं तद् इत्येवम् अनेकेषु प्रत्ययेषु नाम तत् धर्मेषु प्रवर्तनात्वं कल्पनीयम्। सामान्यतः यावन्तः प्रत्ययाः वर्तन्ते तत्रापि एतद्भेदेन सति आत्मनेपदभेदेन सति प्रत्ययाः भिद्यन्ते, परस्मैपदभेदे सत्यपि प्रत्ययाः भिद्यन्ते। तत्तत्प्रत्ययत्वेन नाम तत् तिप्त्वमित्यं तत्तत्प्रत्ययत्वेन सह किं वक्तव्यं? विनिगमन तत्र प्रत्ययत्वेन रूपेण भवता प्रत्ययत्वं ग्राह्यं, तेषु प्रवर्तनात्वं कल्पनीयम्। अतः पुनः इदानीं किं भविष्यति? तनिष्ठ अर्थभावनाभिधानानुकूलशक्तिः इत्यस्य नाम तिप् इत्यादि तिप्निष्ठ अर्थभावनाभिधानानुकूलशक्तिः इत्यस्य तिप्त्वेन सह विनिगमनाविरहः इति वक्तव्यम्। यतोहि लिङ् इति पदार्थः तथा कल्पितः अस्ति, तदादाय विचारः न भविष्यति। अतः पुनः इदानीं तदपेक्षया तिप्त्वं लघुभूतं तिप्त्वमेव भवतु इति पक्षः भवति चेत् 18 तथा धर्माः वर्तन्ते। इतोपि तत्र भेदः 18 इति तत्र श्रूयमाणः एव प्रत्ययवाचकः इत्येतदनुरोधेन लिङ् स्थले अन्यथैव भवति। यजेत् इत्येवम् अन्यथा भवति यजेत इति इत्यत्र त्वं तत्त्वं तिप्त्वम् अवहन्ति इत्यत्र तिप्त्वमित्यनेके धर्माः भवन्ति। तेषु अनेकेषु धर्मेषु किं कल्पनीयं स्यात्? प्रवर्तनात्वं कल्पनीयं स्यादिति गौरवं तु अस्त्येव अस्मिन् मते। सम्यगस्ति। यद् विनिगमनाविरहः तैः उक्तः, सः विनिगमनाविरहः तत्र यदि एवं कोटिक्रमः क्रियते चेत् अन्ततो गत्वा को पर्यवस्यति इति चेत् गौरवे पर्यवस्यति। तस्मात् अयं पक्षः नैव युक्तः इति अत्र वक्तुं शक्यते। इत्येवं मण्डनमिश्र पार्थसारथि मिश्र मतयोः दूषणानि अत्र अभिहितानि। वस्तुतस्तु इत्यनेन तेषां मते इष्टसाधनत्व कृतिसाध्यत्वयोर्विनिगमनाविरहः कथञ्चित् विनिगमनाविरहः परिह्रियते चेत् तार्किकमते यानि दूषणान्युक्तानि तानि अत्रापि भवन्ति।
शक्तिप्रवर्तनवादिमतेऽपि विनिगमनाविरहः तद् स च विनिगमनविरहः कथञ्चित् वार्यते चेत् गौरवं तु अस्ति। अनेकेषु तादृशधर्मेषु प्रवर्तनात्मं कल्पनीयं तदपेक्षया कल्पितः एकः धर्मः भवतु इत्येवम् इत्येवमत्र वक्तुं शक्यते इति। तत्रापि मण्डनमिश्रमते तार्किकमतोक्तदूषणं नाम सामान्यतः तत्र किं भविष्यति इष्टसाधनत्वमित्येव यदि विध्यर्थः इति स्वीक्रियते पूर्वोक्तास्तथा कार्यकारणभावाः न भवन्ति इष्टसाधनत्वविध्यर्थत्वपक्षे तथा अनेके कार्यकारणभावाः इत्यादि न भवति परन्तु तादृशप्रयोगकाले पाकवर्तमानतादृशायं चैत्रः पचेदित्यादि प्रयोगापत्तिः इत्याद्युक्तं तत्तु दूषणादिकमस्त्येव एवञ्च नै समभिव्याहारे अनिष्टसाधनत्वे लक्षणा इत्येवं तत्रापि पुनः अतिरात्रे नातिरात्रे षोडशनं गृह्णाति इत्यत्र अनिष्टसाधनत्वं लक्षयितुं न शक्यते नैलिङ् इत्येतदुभयसमभिव्याहारः अस्ति चेदपि अनिष्टसाधनत्वं लक्षणा न भवति इति तत्र व्युत्पत्त्यन्तरं प्रकल्पनीयम् एवञ्च इति इत्यादि तत्र श्रमः अस्ति शेने इष्टसाधनत्वं वक्तव्यं केषाञ्चित् प्रवृत्तिरस्ति अनिष्टसाधनत्वं तत्र अपि भवतां तत्र नाम बलवदनिष्ठ अनुबन्धित्वम् अभिप्रेतं नाम अनिष्टसाधनत्वम् अभिप्रेतम् एतत् सर्वम् अत्र वक्तुं न शक्यते एकेन इष्टसाधनत्वम् इत्यादि तत्रापि व्युत्पत्त्यन्तरं प्रकल्पनीयं भवति इत्यादि श्रमः अस्ति यद्यपि तत्र एते तथा ब्रूयुः चैत्रः पचेदित्यत्र यथा मीमांसकेन वारणं कृतं स्वप्राक्कालीन स्वज्ञानोपधेयमेव प्रेरणाज्ञानं ग्राह्यं तत्तत् प्रवृत्तिप्रागभावकालिक तत्तल्लिङ् ज्ञान उपधेयं यत् प्रेरणाज्ञानमित्येवं तद्वत् तादृश इष्टसाधनत्वं यदस्ति विध्यर्थ इष्टसाधनत्वं तादृश इष्टसाधनत्वस्य धात्वर्थे अन्वयः कथं वक्तव्यः शुद्धेन स्वरूपसम्बन्धेन अन्वयः मास्तु अपि तु यथा भवद्भिः किं कृतं तत्तत् प्रवृत्ति नाम अनुयोगी स्वत्वं स्वीकृत्य अनुयोगिनी या प्रवृत्तिरस्ति अन्वय अनुयोगिनी या प्रवृत्तिरस्ति तत्तत् प्रवृत्ति प्रागभावकालिक इत्येवमुक्तं तद्वत् अस्माभिरपि वक्तुं शक्यते धात्वर्थेऽन्वेति तत्तद्धात्वर्थ प्रागभावकालिक प्रागभावकाले विद्यमान तत्तद्लिङ्गबोध्य इष्टसाधनत्व आश्रय इष्टसाधनत्व स्वरूप इष्टसाधनत्व स्वरूपसम्बन्धावच्छिन्न आधेयता निरूपकत्वम् इत्येवम् अस्माभिरपि तत्र सम्बन्धः वक्तुं शक्यते इति इष्टसाधनत्ववादिमतेऽपि किं कर्तुं शक्यते अयं दोषः वारयितुं शक्यते तार्किकमते यद्दूषणमुक्तम् इष्टसाधनत्वं स्वतः बुद्धः पाकवर्तमानतादशालमित्यादि यत् उक्तं तत् वारणं कर्तुं शक्यते नाम द्वितीयस्थले तथा वारणं कर्तुं शक्यते द्वितीयस्थले नाम यत्र अन्येन प्रेरणा जाता तत्रापि इष्टसाधनत्वमित्यादि यद् उच्यते चैत्रः पचेदिति यद् उच्यते तद् एवं रीत्या वारयितुं शक्यते परन्तु स्वतः येन इष्टसाधनत्वं ज्ञात्वा प्रवृत्तं तस्मिन् स्थले तु तत्पूर्वं सामान्यतः युष्माभिर्ज्ञातमिति चिन्तयामि पूर्वं कथमिति चेत् कश्चित् चैत्रः पचेदित्युक्तवान् तदुत्तरकाले सः पाकं कर्तुम् आरब्धवान् यदा पाकं करोति अन्यः आगत्य चैत्रः पचेदिति आपादनं चैत्रः पचेदिति पुनः शब्दप्रयोगं करोति अत्र सः प्रयोगः वारणीयः इष्टसाधनत्वाश्रयीभूत पाकानुकूलकृतिमत्वं चैत्रे अबाधितमित्येवं यथा मीमांसकेन वारणं कृतं तथा सम्बन्धे निवेश्य तत्तद्धात्वर्थ तत्तल्लिङ् उपधेय इष्टसाधनत्व आश्रयीभूतः धात्वर्थ इत्येवं वक्तव्यं प्रकृते पाकः धात्वर्थः तादृश प्रागभावकालिकलिङ् पदेन उपधेयम् इष्टसाधनत्वमत्र नास्ति इति कृत्वा सम्बन्धबाधेन तत्र वारणं कर्तुं शक्यते इत्येवं तैः अपि वक्तुं शक्यते परन्तु स्वतःसिद्ध इष्टसाधनत्वस्थले स्वतः एव इष्टसाधनत्वादि बुद्ध्वा येन पुरुषेण प्रवृत्तमस्ति तत्र पाकवर्तमानतादशायां चैत्रः पचेत् इति प्रयोगः यद्युच्यते तादृशप्रयोगस्य इदानीं वारणं कर्तुं न शक्यते यतोहि तत्तत् प्रागभाव एतत् तत्रापि एतादृशगुरुभूतसम्बन्धः अनपेक्षितो भवति किञ्च तत्तत् पाक प्रागभावकालिक प्रागभावकाले विद्यमानं यत् तत्तत् लिङ्गादिपदज्ञानं तदुपधेय इष्टसाधनत्वं
तादृश इष्टसाधनत्व आश्रयः अत्र नास्ति इति तत्रापि एवं वारणं कर्तुं शक्यते। अस्मिन्नपि स्थले एवं वारणं कर्तुं शक्यते, येन स्वतः इष्टसाधनत्वादिकं बुद्ध्वा प्रवृत्तं तत्रापि एवं वारणं कर्तुं शक्यते। परन्तु किम् उच्यते, एतादृशगुरुभूतसम्बन्धः तैः नैव स्वीकृतः अस्ति, स्वरूपसम्बन्धः इत्येव तैः उच्यते। किञ्च लघुभूतेनैव स्वरूपसम्बन्धेन उपपत्तौ एतादृशगुरुभूतसम्बन्धः केवलं दोषवारणार्थमेव अङ्गीकार्यमित्येवमापतति। अस्माकं तावत् प्रयोजकत्वमित्येव तत्र प्रयोज्यत्वमिति सम्बन्धः, प्रयोज्यत्वञ्च साक्षात् सम्बन्धः नास्ति, स च परम्परासम्बन्धः एव वर्तते। गुरुभूतसम्बन्धः अस्माभिः वस्तुतन्त्रे एव वर्तते। तत्र एतादृश अनुरोधेन अस्माभिः स्वीक्रियते चेत् दोषो नास्ति। युष्माकं तावत् इष्टसाधनत्वं स्वरूपसम्बन्धेनैव अन्वेतुं योग्यं, पुनः तत्र तादृशदोषः भवतीति कृत्वा तद्वारणार्थं साक्षात् सम्बन्धः परित्यक्तव्यः इत्यादि शमः अत्र अस्मिन् पक्षे उद्भावयितुं शक्यते। आहत्य एतेषु पक्षेषु दोषाः वर्तन्ते इत्येवं अङ्गीकृत्य एते पक्षाः तत्र वारणीयाः भवन्ति इत्येवम् अत्र ग्रन्थकृताम् अभिप्रायः अस्ति। तत्र अग्रे व्याख्यानं तदग्रिमकक्षायां भवतु। नमस्कारः।